प्रिय छात्राः, दशमकक्षायाः शेमुषी इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयं व्यायामः सर्वदा पथ्यः इति तृतीयपाठस्य द्वितीयं पाठांशं पठामः। तर्हि आदौ वयं चतुर्थं श्लोकं पठामः। श्लोकः अस्ति: न चास्ति सदृशं तेन किञ्चित् स्थौल्यापकर्षणं न च व्यायामिनं मर्त्यमर्दयन्त्यर्यो बलात्। इदानीम् अस्य श्लोकस्य पदच्छेदं पठामः। न च अस्ति सदृशं तेन किञ्चित् स्थौल्यापकर्षणं न च व्यायामिनं मर्त्यम् अर्दयन्ति अर्यः बलात् इति अत्र अस्मिन् श्लोके पदानि सन्ति। अग्रे अस्य अन्वयं पठामः। अन्वयः भवति: तेन व्यायामेन सदृशं च स्थौल्य अपकर्षणं किञ्चित् न अस्ति, व्यायामिनं मर्त्यम् अर्यः च बलात् न अर्दयन्ति इति अन्वयः भवति। इदानीम् अस्य व्याकरणांशान् अपि पश्यामः। आदौ सन्धियुक्तपदानि पठामः। प्रथमं पदमस्ति चास्ति। अस्य सन्धिविच्छेदः भवति च धन अस्ति। अत्र दीर्घसन्धिः भवति। द्वितीयं पदमस्ति मर्त्यमर्दयन्त्यर्यः। अस्य पदस्य सन्धिविच्छेदः भवति मर्त्यं धन अर्दयन्ति धन अर्यः। इदानीं प्रत्ययान्तपदानि पश्यामः। श्लोकेऽस्मिन् एकमेव प्रत्ययुक्तं पदमस्ति व्यायामिनम्। अत्र व्यायाम इति पदात् इनि प्रत्यय भवति। अग्रे श्लोके आगतान् शब्दार्थान् पठामः। तेन अस्य पर्यायपदं भवति अमुना। हिन्द्याम् अर्थः भवति उससे। व्यायामेन व्यायाम के द्वारा। सदृशं समानम अर्थात तुल्य। च और स्थौल्यापकर्षणं स्थौल्यस्य अपकर्षणम् इति स्थौल्यापकर्षणम्। हिन्द्याम् अर्थः भवति मोटापे को दूर करने वाला। किंचित कुछ भी। स्वल्प। न नो अर्थात नहीं। अस्ति वर्तते है। व्यायामिनं व्यायामं यह करोति तम अर्थात व्यायाम करने वाले को। मर्त्यम मनुष्यम मानव को। अर्यः शत्रुवः शत्रु रोग इत्यादि जो शत्रु हैं। बलात् हठात बलपूर्वक। न नहीं। अर्दयन्ति नाशयन्ति नष्ट करते अथवा कुचलते हैं।
शब्दार्थानन्तरं स्य सरलार्थमपि पठामः। सरलार्थः भवति उसके अर्थात व्यायाम के समान मोटापे को दूर करने वाला कुछ भी नहीं है। व्यायाम करने वाले मनुष्य को जो रोग इत्यादि शत्रु हैं वे बलपूर्वक भी नहीं कुचल पाते हैं। अर्थात शरीर की स्थूलता को दूर करने के लिए व्यायाम से श्रेष्ठ कोई अन्य उपाय नहीं है। इदानीम् अग्रिमं पंचमं श्लोकं पठामः। श्लोकः अस्ति न चैनं सहस्राक्रम्य जरा समधिरोहति स्थिरीभवति मांसं च व्यायामाभिरतस्य च इति। अस्य आदौ पदच्छेदं पठामः। पदानि सन्ति न च एनं सहसा आक्रम्य जरा समधिरोहति स्थिरीभवति मांसं च व्यायामाभिरतस्य च इति। एतानि अस्मिन् श्लोके आगतानि पदानि। अग्रे अन्वयं पश्यामः। अन्वयः भवति एनं च जरा सहसा आक्रम्य न समधिरोहति व्यायामाभिरतस्य च मांसं स्थिरीभवति इति अन्वयः भवति। अधुना अस्यापि व्याकरणांशान् पठामः। सन्धियुक्तपदानि भवन्ति। प्रथमं पदमस्ति चैनम्। अस्य सन्धिविच्छेदः भवति च धन एनम्। सहसाक्रम्य सहसा धन आक्रम्य। प्रत्ययान्त पदानि पश्यामः। अत्रापि प्रत्यययुक्तम् एकं पदम् अस्ति आक्रम्य। अस्मिन् पदे आङ् उपसर्गपूर्वकं क्रम धातोः ल्यप् प्रत्ययः भवति। श्लोके आगतान् शब्दार्थान् पश्यामः। शब्दार्थाः भवन्ति एनं व्यायामिनम् अर्थात इसको व्यायाम करने वाले को। जरा वृद्धावस्था बुढ़ापा। सहसा अकस्मात अचानक। आक्रम्य आक्रमणं कृत्वा आक्रमण करके। समधिरोहति आरोहणं करोति इति समधिरोहति इत्यस्य अत्र समान भावार्थः भवति। हिन्द्याम् अर्थः भवति चढ़ता है आता है इत्यपि अर्थः भवितुम् अर्हति। व्यायामाभिरतस्य व्यायामे अभिरतस्य अर्थात व्यायाम में रत रहने वाले या करने वाले को या का। च और मांसम मांस
स्थिरीभवति, स्थिरः भवति इति स्थिरीभवति, यस्य अर्थः भवति हिंद्यां स्थिर हो जाता है या ठहर जाता है। सरलार्थम पठामः। इस व्यक्ति को अर्थात व्यायाम करने वाले को बुढ़ापा भी अचानक नहीं आता तथा व्यायाम में तल्लीन रहने वाले व्यक्ति का मांस भी स्थिर हो जाता है। अर्थात निरंतर व्यायाम करने वाला व्यक्ति शारीरिक सौष्ठव के कारण उम्र होने पर भी बूढ़ा नहीं लगता है। इदानीम् अग्रिमं षष्ठं श्लोकं पठामः। श्लोकः भवति व्यायामस्मिन् गात्रस्य पद्भ्यामुद्वर्तितस्य च व्याधयो नोपसर्पन्ति वैनतेयमिवोरगाः वयोरूपगुणैर्हीनमपि कुर्यात् सुदर्शनम् इति षष्ठः श्लोकः अस्ति। इदानीं वयम् अस्य पदच्छेदं पठामः। पदानि भवन्ति व्यायामस्मिन् गात्रस्य पद्भ्याम् उद्वर्तितस्य च व्याधयः न उपसर्पन्ति वैनतेयम् इव उर्गाः वयोरूपगुणैः हीनम् अपि कुर्यात् सुदर्शनम्। अग्रे अस्य अन्वयमपि पठामः। अन्वयः भवति व्यायामस्मिन् गात्रस्य पद्भ्याम् उद्वर्तितस्य च नरस्य वैनतेयम् उर्गाः इव व्याधयः न उपसर्पन्ति। व्यायामः वयोरूपगुणैः हीनं जनम् अपि सुदर्शनं कुर्यात् इति अस्य अन्वयः भवति। अधुना अस्य व्याकरणांशान् अपि पठामः। आदौ सन्धियुक्तपदानि पश्यामः। नोपसर्पन्ति अस्मिन् पदे अस्य सन्धिविच्छेदः भवति। न धन उपसर्पन्ति। द्वितीयं पदम् अस्ति वैनतेयमिवोरगाः। अत्र वैनतेयं धन इव धन उर्गाः इति अस्यापि सन्धिविच्छेदः भवति। तथैव तृतीयं पदम् अस्ति वयोरूपगुणैर्हीनमपि। अस्य पदस्य सन्धिविच्छेदः भवति वयोरूपगुणैः धन हीनं धन अपि। अग्रे प्रत्ययान्तपदानि पठामः। अस्मिन् श्लोकेऽपि एकमेव प्रत्ययुक्तं पदम् अस्ति उद्वर्तितस्य। अत्र उत् उपसर्गपूर्वकं वृत् धातोः क्त प्रत्ययः भवति। अग्रे श्लोकस्य शब्दार्थान् पठामः। व्यायामस्मिन् गात्रस्य व्यायामेन स्विन्नानि गात्राणि यस्य तस्य। अर्थात
व्यायाम से गीले शरीर वाले मनुष्य के पदभ्याम चरणाभ्याम, दोनों पैरों से, उद्वर्तितस्य ऊपर उठे हुए के, वैनतेयम गरुडम गरुड़ को, उर्गाः सर्पाः सांप इव समानम जैसे या की तरह, व्याधयः रोगाः व्याधियां, न नहीं, उपसर्पन्ति समीपम पास, आगच्छन्ति आते हैं, वयः आयु आयु या फिर उम्र, रूप गुणैः रूप एवं गुणों से, हीनम रहितम हीन, जन्म मनुष्यम मनुष्य को, अपि भी सुदर्शनम दर्शनीयम अर्थात देखने योग्य, कुर्यात् कुर्वीत करता है, इति श्लोकस्य शब्दार्थाः भवन्ति। अग्रे अस्य सरलार्थं पठामः। सरलार्थः भवति जिसके अंग व्यायाम से गीले हों तथा जो दोनों पैरों को ऊपर उठाने वाले आसन करता हो, उसके पास रोग उसी प्रकार नहीं आते जैसे कि गरुड़ के पास सांप। साथ ही व्यायाम आयु रूप एवं गुणों से हीन मनुष्य को भी दर्शनीय बना देता है। कहने का भाव है, व्यायाम से हमारे शरीर में रोग नहीं आते तथा अधिक उम्र वाला हो या कुरूप या फिर गुणहीन व्यक्ति, वह भी व्यायाम करने से सुगठित शरीर वाला होकर दर्शनीय हो जाता है, सुंदर हो जाता है। इति अस्य श्लोकस्य अर्थः भवति। तो प्रिय छात्राः, अद्य वयं तृतीय पाठस्य द्वितीयं पाठांशं पठितवन्तः। तत्रापि श्लोकत्रयं भवन्तः पाठितस्य पाठांशस्य अभ्यासं कुर्वन्तु। शीघ्रमेव वयम् अग्रिमे भागे पुनः मिलामः। शुभमस्तु। नमो नमः। धन्यवादः।